श्रीगणेशाय नमः। अथ श्री गोपाल स्तोत्र। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्रीनारद ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानम् सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशीमधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं। कालिन्दी जलसंसर्गी शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्न रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः। दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः। त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः। अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्र। पुरन्दर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभां जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इह लोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्रम्। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं। धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च। स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च। विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता देव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्रम्। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता। श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानम् सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसां हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशी मधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद्गोपान् व्याहरन्तं गवां गणं कालिन्दी जलसंसर्गी शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्न रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्रम्। पुरन्दर उवाच। नमो देव्यै महादेव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः। इहलोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत् तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्रम्। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम्। धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च। स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च। विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता देव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्रम्। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता। श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानम् सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं। व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं। गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं। हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं। रुचिरौष्ठपुटन्यस्त वंशी मधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं। प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं। कालिन्दी जलसंसर्गी शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित्। रत्नभूधर संलग्न रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्र। पुरंदर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इहलोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्र। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च। त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता देव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्रम्। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानम् सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशीमधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद्गोपान् व्याहरन्तं गवां गणं कालिन्दीजलसंसर्गि शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्न रत्नासनपरिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः। त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं। राजवल्लभतामेति भवेत् सर्वजनप्रियः। अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्र। पुरन्दर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः। आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः। इह लोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्र। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं। धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च। स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च। विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता दिव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्र। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता। श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानं सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशीमधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं क्षोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद्गोपान् व्याहरन्तं गवां गणं कालिन्दीजलसंसर्गि शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्न रत्नासनपरिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः। त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः। अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्रम्। पुरन्दर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहं बभूव विश्वं सहसा दुग्धपूर्णं च नारद दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान्धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इह लोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं सुचिरं निवसेत् तत्र कुरुते कृष्णसेवनं न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्र। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता दिव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्र। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानं सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालं। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणां। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजां कदम्बकुसुमोद्बद्ध वनमालाविभूषितां गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसां हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशीमधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतां शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतां प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकां योधयन्तं क्वचिद्गोपान् व्याहरन्तं गवां गणं कालिन्दीजलसंसर्गी शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्न रत्नासनपरिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवाम्। अथ श्री सुरभि स्तोत्र। पुरंदर उवाच। नमो देव्यै महादेव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभां जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इह लोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं न पुनर्भवनं तस्य ब्रह्मपुत्रो भवे भवेत्। अथ श्री गौमाता स्तोत्र। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता देव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्रम्। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्ण प्रीत्यर्थे जपे वा पाठे विनियोगः। ध्यानम् सजल जलद नीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशी मधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दी जलसंसर्गि शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्न रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः। दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः। त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः। अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्र। पुरंदर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इहलोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्र। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं। धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च। स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च। विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता दिव्यार्पणमस्तु। अथ श्री गोपाल स्तोत्र। ॐ अस्य श्री गोपाल स्तवराजमन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्ण प्रीत्यर्थे। जपे वा पाठे विनियोगः। ध्यानं सजलजलदनीलं दर्शितोद्दारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकीलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोदबद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमालाविभूषितं गण्डमण्डलसंसर्गि चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंक्षोभ चलिताम्बरसञ्चयं रुचिरौष्ठपुटन्यस्त वंशीमधुरनिःस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुरतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः। यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दी जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दीजलसंसर्गि शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्न रत्नासनपरिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभीकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिःस्वनैः सवत्सैरुन्मुखैः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यैर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः। त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः। अचलां श्रियमाप्नोति सौवाग्मी जायते ध्रुवम्। अथ श्री सुरभि स्तोत्रम्। पुरन्दर उवाच। नमो दिव्यै महादिव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांसायै नमो नमः। नमः कृष्णप्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसुः आविर्बभूव तत्रैव ब्रह्मलोके सनातनि। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभां जगाम सा च गोलोकं ययुर्देवादयो गृहं। बभूव विश्वं सहसा दुग्धपूर्णं च नारद। दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान्धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इहलोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरं। सुचिरं निवसेत्तत्र कुरुते कृष्णसेवनं। न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। अथ श्री गौमाता स्तोत्रम्। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती। खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः। सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने। ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः। अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी। नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा। ऋषयो रोमकूपेषु गोमये पद्मधारिणी। रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं। धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च। स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च। विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा। गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। श्री गोपाल सुरभि गौमाता देव्यार्पणमस्तु।